गीतनिर्झर्याम्। संसिद्धाः स्याम वयं, संसिद्धाः स्याम वयं, संसिद्धाः स्याम वयं एकदा। ॐ चित्ते खलु विश्वासः, पूर्णो हि विश्वासः, संसिद्धा स्याम वयं एकदा। स्वस्तिर्भूयात् सर्वेषां, स्वस्तिर्भूयात् सर्वेषां, स्वस्तिर्भूयात् सर्वेषां सर्वदा। ॐ चित्ते खलु विश्वासः, पूर्णो हि विश्वासः, संसिद्धा स्याम वयम् एकदा। वयं चलाम सम्मिल्य, वयं चलाम सम्मिल्य, वयं चलाम सम्मिल्य एकदा। ॐ चित्ते खलु विश्वासः, पूर्णो हि विश्वासः, संसिद्धा स्याम वयम् एकदा। रुचिकरं मधुरं च गीतमेतत् प्रियप्रेक्षकाः, परम् अर्धहोरावधिकः समयः वार्तावल्याः अधुना तु समाप्यमानः। तावत् भवत् प्रेषित प्रतिस्पन्दनैः ओतप्रोतानां पत्राणां माध्यमेन प्रेरिताः भूत्वा पुनरपि अग्रिमसप्ताहे आयास्यामः वयम् इति सूचयन्तः सम्प्रति सादरं सस्नेहं सविनयं च नुमः सर्वान्। वयं न भीता केभ्योऽपि, वयं न भीता केभ्योऽपि, वयं न भीता केभ्योऽपि साम्प्रतम्। ॐ चित्ते खलु विश्वासः, पूर्णो हि विश्वासः, संसिद्धा स्याम वयम् एकदा। संसिद्धाः स्याम वयं, संसिद्धाः स्याम वयं, संसिद्धाः स्याम वयम् एकदा। ॐ चित्ते खलु विश्वासः, पूर्णो हि विश्वासः, संसिद्धा स्याम वयम् एकदा। संसिद्धाः स्याम वयम् एकदा, संसिद्धाः स्याम वयम्।